वक्रतुण्डमहाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। सरस्वती नमस्तुभ्यं वरदे कामरूपिणि विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। गुरवे सर्वलोकानां विषजे भवरोगिणां निधये सर्वविद्यानां दक्षिणामूर्तये नमः। ईश्वरो गुरुरात्मेति मूर्तिभेदविभागिने व्योमवद्व्याप्तदेहाय दक्षिणामूर्तये नमः। नारायणं पद्मभुवं वसिष्ठं शक्तिं च तत्पुत्रपराशरं च व्यासं शुकं गौडपदं महान्तं गोविन्दयोगीन्द्रमथास्य शिष्यम् श्रीशङ्कराचार्यमथास्य पद्मपादं च हस्तामलकं च शिष्यम् तं तोटकं वार्तिककारमन्यान् अस्मद्गुरून् सन्ततमानतोऽस्मि। सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। श्रुतिस्मृतिपुराणानामालयम् करुणालयम् नमामि भगवत्पादं शङ्करं लोकशङ्करम्। अपार करुणा सिन्धुं ज्ञानदं शान्तरूपिणम् श्रीचन्द्रशेखरगुरुं प्रणमामि मुदान्वहम्। यत्कृपालेशमात्रेण पुमान् पूर्णः प्रजायते तं वन्दे ब्रह्मविद्धुर्यम् सद्गुरुं चन्द्रशेखरम्। साक्षात्कृतं दयानन्दं परमार्थस्वरूपिणम् तत्त्वज्ञानप्रकाशतारम् प्रणतोऽस्मि परं पदम्। शान्तिः। मौनो व्याख्या प्रकटितपरब्रह्मतत्त्वं युवानम् मौनव्याख्या प्रकटितपरब्रह्मतत्त्वं प्रकटितपरब्रह्मतत्त्वं युवानम् युवानम् शिष्टान्तेव सदृशिकनैरावृतं ब्रह्मनिष्ठैः वसिष्ठान्ते वसिष्ठान्ते वसदृशिगणैरावृतं वसदृशिगणैरावृतं ब्रह्मनिष्ठैः ब्रह्मनिष्ठैः आचार्येन्द्रं करकलितचिन्मुद्रमानन्दरूपम् आचार्येन्द्रं आचार्येन्द्रं करकलितचिन्मुद्रमानन्दरूपम् करकलितचिन्मुद्रमानन्दरूपम् आत्मारामं मुदितवदनं दक्षिणामूर्तिमीडे स्वात्मारामं मुदितवदनं दक्षिणामूर्तिमीडे स्वतविटपि समीपे भूमिभागे निषण्णम्
वटविटपि समीपे भूमिभागे निषण्णम् सकलमुनिजनानां ज्ञानदातारमादात् सकलमुनिजनानां सकलमुनिजनानां ज्ञानदातारमादात् ज्ञानदातारमादात् त्रिभुवनगुरुमीशं दक्षिणामूर्तिदेवम् त्रिभुवनगुरुमीशं दक्षिणामूर्तिदेवम् जननमरणदुःखच्छेदतक्षं नमामि जननमरणदुःखच्छेददक्षं नमामि चित्रं गततरो मूले वृद्धा शिष्या गुरुर्या चित्रं वडतरोर्मूले वृद्धा शिष्या गुरुर्युवा गुरुस्तु मौनं व्याख्यानं शिष्यास्तु छिन्नसंशयाः गुरोस्तु गुरोस्तु मौनं व्याख्यानं शिष्याश्चिन्नसंशयाः निधये सर्वविद्यानां शचीपवरोगिणाम् निधये निधये सर्वविद्यानां सर्वविद्यानां भवरोगिणां भवते भवरोगिणाम् गुरवे सर्वलोकानां दक्षिणामूर्तये नमः गुरवे गुरवे सर्वलोकानां सर्वलोकानां दक्षिणामूर्तये दक्षिणामूर्तये नमः नमः ॐ नमः प्रणवार्थाय शुद्धज्ञानैकमूर्तये ॐ नमः प्रणवार्थाय प्रणवार्थाय शुद्धज्ञानैकमूर्तये शुद्धज्ञानैकमूर्तये निर्मलाय प्रशान्ताय दक्षिणामूर्तये नमः निर्मलाय निर्मलाय प्रशान्ताय प्रशान्ताय दक्षिणामूर्तये दक्षिणामूर्तये नमः नमः ईश्वरो गुरुरात्मेति मूर्ते भेदविभागिने ईश्वरो ईश्वरो गुरुरात्मेति मूर्तिभेदविभागिने मूर्तिभेदविभागिने व्योमवद्व्याप्तदेहाय दक्षिणामूर्तये नमः व्योमवद्व्याप्तदेहाय व्योमवद्व्याप्तदेहाय दक्षिणामूर्तये दक्षिणामूर्तये नमः नमः विश्वं दर्पणदृश्यमाननगरी तुल्यं निजान्तर्गतम् विश्वं दर्पणदृश्यमाननगरं दर्पणदृश्यमाननगरीतुल्यं निजान्तर्गतम् निजान्तर्गतम् यन्नात्मनि मायया बहिरिवोभूतं यथा निद्रया पश्यन्नात्मनि पश्यन्नात्मनि मायया मायया बहिर्भूतं बहिर्भूतं यथा यथा निद्रया निद्रया यः साक्षात् कुरुते प्रबोधसमये स्वात्मानमेवाद्वयम् यः यः साक्षात् साक्षात् स्फुरते कुरुते प्रबोधसमये प्रबोधसमये स्वात्मानमेवाद्वयम् स्वात्मानमेवाद्वयम् तस्मै श्रीगुरुमूर्तये नम इदम् श्रीदक्षिणामूर्तये तस्मै तस्मै गुरुमूर्तये श्रीगुरुमूर्तये नमः नम इदं इदं दक्षिणामूर्तये दक्षिणामूर्तये बीजस्यान्तरिवाङ्कुरो जगदिदं प्राङ्निर्विकल्पं पुनः बीजस्यान्तरिवाङ्कुरो बीजस्यान्तरिवाङ्कुरो जगदिदं जगदिदमाङ्निर्विकल्पं प्राङ्निर्विकल्पः पुनः मायाकल्पितदेशकालकलना वैचित्र्यचित्रीकृतम् माया कल्पितदेशकालना मायाकल्पितदेशकालकलना वैचित्र्यचित्रीकृतम् वैचित्र्यचित्रीकृतम् मायावीव विजृम्भयत्यपि महायोगी वयस्वेच्छया
मायावीव विजृम्भयत्यपि महायोगीव यस्य तस्मै श्रीगुरुमूर्तये नमः। श्रीदक्षिणामूर्तये तस्मै गुरुमूर्तये गुरुमूर्तये नमः श्रीदक्षिणामूर्तये यस्यैव स्फुरणं सदात्मकमसत्कल्पार्थकं भासते यस्यैव स्फुरणं सदात्मकं सत्कल्पार्थकं भासते तत्त्वमसीति वेदवचसा यो बोधयत्याश्रिता तत्त्वमसि वेदवचसा यो बोधयत्याश्रितान् यत्साक्षात्करणाद् भवेन्न पुनरावृत्तिर्भवाम्भोनिधौ यत्साक्षात्करणाद् भवेन्नरावृत्तिर्भवाम्भोनिधौ तस्मै श्रीगुरुमूर्तये नमः। श्रीदक्षिणामूर्तये तस्मै श्री गुरुमूर्तये नमः दक्षिणामूर्तये नानाच्छिद्रघटोदरस्थितमहादीपप्रभाभास्वरम् नानाच्छिद्रघटोदरस्थितमहादीपप्रभास्वरम् यस्य तु चक्षुरादिकरणद्वारा बहिस्पन्दते ज्ञानयस्य चक्षुरादिकरणद्वारा बहिस्पन्दते जानामीति तमेव भान्तमनुभाति तत्समस्तं जगत् जानामि तमेव भान्तमनुभाति तत्समस्तं जगत् तस्मै श्रीगुरुमूर्तये नमः। श्रीदक्षिणामूर्तये तस्मै श्री गुरुमूर्तये नमः श्रीदक्षिणामूर्तये देहं प्राणमपीन्द्रियाण्यपि चलां बुद्धिं च शून्यो विदुः देहं प्राणमपीन्द्रियाण्यपि चलां बुद्धिं च शून्यं विदुः कालान्धजडोपमास्त्वमिति भ्रान्तादृशं वादिनः मायाशक्तिविलासकल्पितमहाव्यामोहसंहारिणे मायाशक्तिविलासकल्पितमहाव्यामोहसंहारिणे मये श्रीगुरुमूर्तये नमः। श्रीदक्षिणामूर्तये तस्मै श्री गुरुमूर्तये नमः श्रीदक्षिणामूर्तये रागुग्रस्तदिवाकरेन्दुसदृशो मायासमाच्छादनात् रागुग्रस्तदिवाकरेन्दुसदृशो मायासमाच्छादनात् त्रखरणोपसंहरतो यो भूत्सुषुप्तः पुमान् सन्मात्रकरणोपसंहरतो यो भूत्सुषुप्तः पुमान् आगस्वाप्समिति
प्रबोधसमये यः प्रत्यभिज्ञायते प्राग्स्वाप्समिति प्राग्स्वाप्समिति प्रबोधसमये प्रबोधसमये यः यः प्रत्यभिज्ञायते प्रत्यभिज्ञायते तस्मै श्रीगुरुमूर्तये नमः। इदं श्रीदक्षिणामूर्तये तस्मै तस्मै श्रीगुरुमूर्तये नमः श्रीगुरुमूर्तये नमः। इदं दक्षिणामूर्तये श्रीदक्षिणामूर्तये बाल्यादिष्वपि जाग्रदादिषु तथा सर्वास्ववस्थास्वपि बाल्यादिष्वपि बाल्यादिष्वपि जाग्रदादिषु तथा तथा सर्वास्ववस्थास्वपि सर्वास्वपि व्यावृत्ता स्वनुवर्तमानमगमित्यन्तस्फुरन्तं सदा व्यावृता व्यावृत्ता स्वनुवर्तमानमगमित्यन्तः स्वनुवर्तमानमगमित्यन्तः स्फुरन्तं सदा आत्मानं प्रकटीकरोति भजतां यो मुद्रया भद्रया स्वात्मानं स्वात्मानं प्रकटीकरोति प्रकटीकरोति भजतां भजतायो मुद्रया मुद्रया भद्रया भद्रया तस्मै श्रीगुरुमूर्तये नमः। श्रीदक्षिणामूर्तये तस्मै श्रीगुरुमूर्तये नमः श्रीगुरुमूर्तये इदं नमः। इदं श्रीदक्षिणामूर्तये श्रीदक्षिणामूर्तये विश्वं पश्यति कार्यकारणतया स्वस्वामि सम्बन्धतः विश्वं पश्यति पश्यति कार्यकारणतया कार्यकारणतया स्वस्वामि स्वसंबद्धः सम्बद्धः सम्बन्धतः शिष्याचार्यतया तथैव पितृपुत्रात्मना भेदतः शिष्याचार्यतया शिष्याचार्यतया तथैव तथैव पितृपुत्राद्यात्मना पितृपुत्राद्यात्मना भेदतः स्वप्ने जागृति वा ययेष पुरुषो मया परिभ्रामितः स्वप्ने स्वप्ने जाग्रति वा जागृति येष पुरुषो माया परिभ्रान्तः तस्मै श्रीगुरुमूर्तये नमः। श्रीदक्षिणामूर्तये तस्मै श्रीगुरुमूर्तये श्रीगुरुमूर्तये नमः नमः। इदं श्रीदक्षिणामूर्तये श्रीदक्षिणामूर्तये भूतं भांस्य नलो नीलोऽम्बरमहर्नाथो गिमांशुः पुमान् भूरम्बास्य नलो नीलो परमहर्नाथो हिमांशुः पुमान् पूरं भांस्य तु भास्य भांस्य विद्या भाति चराचरात्मकमिदं यस्यैव मूर्त्यष्टकम् भाति चराचरात्मकमिदं यस्यैव मूर्त्यष्टकम् नान्यत् किञ्चन विद्यते बिभ्रशतां यस्मात् परस्माद् विभोः नान्यत् किञ्चन विद्यते बिभ्रशतां यस्मात् परस्माद् विभोः श्रीगुरुमूर्तये नमः। श्रीरामूर्तये तस्मै श्रीगुरुमूर्तये नमः। इदं श्रीदक्षिणामूर्तये सर्वात्मत्वमिति स्फुटीकृतमिदं यस्मादमुष्मिन् स्तवे
सर्वात्मत्वमिति सर्वात्मत्वमिति स्फुटीकृतमिदं तस्मादश्नुमस्तवे स्तवे श्रवणात् तदर्थपठनात् ध्यानात् च सङ्कीर्तनात् तेनास्य श्रवणादर्थमननाद्यानाच्च सङ्कीर्तनात् सर्वात्मत्वमहाविभूतिसहितं साधीश्वरत्वं स्वतः सर्वात्मत्वमहाविभूतिसहितं स्यादीश्वरत्वं स्वतः एतत् पुनरष्टधा परिणतं चैश्वर्यमव्याहतम् सिद्ध्येतत् पुनरष्टधा परिणतं चैश्वर्यमव्याहतम् इयं दशश्लोकी रूपा इयं कृतिः शङ्करभगवत्पादैः विरचिता अस्माभिः दृष्टं दक्षिणामूर्तिस्तोत्रम् इति तस्य ग्रन्थस्य आचार्यः शङ्करभगवत्पादाः दक्षिणामूर्ति इति तस्य पदस्य अर्थः स्तोत्रम् इति दक्षिणामूर्तिस्तोत्रम् स्तोत्रम् इत्यस्य अर्थः स्तुतिः स्तवः एतैः श्लोकैः द्वारा शङ्करभगवत्पादाः दक्षिणामूर्तेः महिमां प्रकटीकरोति अयं दक्षिणामूर्तिः कः इति पृच्छेत् ईश्वरः एव स्वयं दक्षिणामूर्तिः इति उच्यते ब्रह्मविद्यायाः गुरुः आदिगुरुः सः एव दक्षिणामूर्तिः साक्षात् ब्रह्मविद्यायाः गुरुः सः कदापि कस्यापि शिष्यः न आसीत् सः स्वयम् एव साक्षात् ब्रह्मविद्या गुरुः अस्ति किमर्थं दक्षिणामूर्तिः इति उच्यते तस्य पदस्य अर्थः विस्तारेण दृष्टः दक्षिणा इति शब्दस्य अर्थः दक्षिणदिक् दक्षिणामूर्तिः दक्षिणदिक् अभिमुखः दक्षिणदिक् अभिमुखः दक्षिणामूर्तिः दक्षिणा इति इत्युक्ते दिशः दक्षिणदिक् अभिमुखः दक्षिणामूर्तिः दक्षिणदिशः सर्वे जनाः भीताः तस्य दिशः स्वामी यमधर्मराजः मृत्युसूचक यमधर्मराजात् वयं सर्वे भीताः स्मः परन्तु दक्षिणामूर्तिः निर्भयतया
दक्षिणदिशम् एव अभिमुखीकृत्य तिष्ठति। न केवलम् अभिमुखीकरोति किन्तु तं विनाशयति अपि। अतः एव सः दक्षिणामूर्तिः कालस्यापि कालः। कालस्यापि कालः इति उच्यते। यत्कोऽपि तं दक्षिणामूर्तिं शरणं गच्छति सः अपि मृत्युं यमधर्मराजं वा जेतुं शक्नोति। अतः एव सः दक्षिणामूर्तिः ब्रह्मविद्यया मृत्युं जेतुं शक्नोति इति दक्षिणदिशम् अभिमुखीकृत्य वर्तते। दक्षिणाभिमुखा मूर्तिः यस्य सः दक्षिणामूर्तिः। अन्य अर्थः अपि दृष्टवन्तः। दक्षिणः इत्युक्ते समर्थः इत्यर्थः। यः समर्थः निपुणः अमूर्तिः अमूर्तिश्च तस्य रूपं नास्ति, अरूपः अन्यः अर्थः अपि अस्ति। अस्मिन् स्तोत्रे दक्षिणामूर्तेः महिमानं वर्णयति शङ्करभगवत्पादाः वर्णयन्ति। तेन आचार्यः सर्वेषाम् उपनिषदां सारं प्रकटयति। सर्वासाम् उपनिषदां सारम् एतैः श्लोकैः सम्यक् प्रकटीकरोति शङ्करभगवत्पादः प्रकटीकुर्वन्ति। अस्माभिः गतवर्गे दृष्टं प्रथम ध्यानश्लोकस्य अर्थः कः इति दृष्टम्। मौनव्याख्या इति प्रथमः ध्यानश्लोकः। अस्य श्लोकस्य चतुर्थपङ्क्तौ ईडे इति पदमस्ति। दक्षिणामूर्तिम् ईडे इत्युक्ते अहं नमस्करोमि इत्यर्थः। अहं दक्षिणामूर्तिं प्रति नमस्कारान् समर्पयामि। मौनव्याख्या प्रकटित परब्रह्मतत्त्वम् इति प्रथमा पङ्क्तिः। भगवान् दक्षिणामूर्तिः मौनव्याख्येन परब्रह्मतत्त्वं प्रकटीकृतवान्। तस्य शिष्याः वर्तन्ते सनकादिऋषयः। ते एव प्रारम्भाः शिष्याः। तत्र उपविष्टाः। कथं दक्षिणामूर्तिः शिष्यान् प्रति उपदिष्टवान् इति चेत् केवलं सङ्कल्पमात्रेण दक्षिणामूर्तिः स्वशिष्यान् प्रति विद्यायाः सङ्क्रमणं कृतवान्। अत एव तस्य उपदेशः मौनपूर्वकः वर्तते। अतः एव मौनव्याख्या इत्यत्र व्याख्या शब्दस्य अर्थः उपदेशः। व्याख्यानं शिक्षणम् इत्यर्थः। व्याख्यानं मौन उपदेशः। मौन उपदेशः तु केवलं सनकादिऋषीणां कृते एव फलप्रदः अभवत्। अस्माकं कृते न। स्वामीजी वदति मौनव्याख्यानस्य इति अन्यत् अपि व्याख्यानं ददाति पूज्यस्वामीजी। अत्र मौनमिति शब्दस्य
वाक्यार्थः इत्युक्ते वाच्यार्थः न ग्राह्यः। यदि वाच्यार्थं स्वीकुर्मः तर्हि मौनम् इत्युक्ते सैलेन्स्। मौनेन किम् उपदेष्टुं शक्यते। अतः मौनमिति अस्य पदस्य वाच्यार्थः न गृहीत्वा अन्य अर्थः इत्युक्ते परब्रह्मणः बोधनं लक्षणया बोधनम् इति स्वीकरणीयम्। किमर्थं? ब्रह्मणः साक्षात् वर्णनं कर्तुं शक्यते। उपनिषत् अपि वदति यतो यतो वाचो निवर्तन्ते अतः एव मौनव्याख्या। अतः एव मौनव्याख्या इति उच्यते। लक्षणावृत्त्या परब्रह्मतत्त्वं प्रकटयति इत्यर्थः। ब्रह्मणः साक्षात् शब्दैः प्रतिपादनं कर्तुं न शक्यते। तत्र श्रुतिप्रमाणमपि अस्ति। श्रुतयः अपि बहु प्रदेशेषु वदन्ति यतो वाचो निवर्तन्ते श्रोत्रस्य श्रोत्रं मनसः मनः वाचोः वाक् ब्रह्म न तु विषयः। कैः इन्द्रियैः अपि विषयीकर्तुं न शक्यं ब्रह्मतत्त्वम्। अतः एव मौनव्याख्या लक्षणावृत्त्या ब्रह्मोपदेशं। लक्षणावृत्त्या वृत्तिः इत्युक्ते परोक्षबोधनम्, इन्डैरेक्ट्लि इत्यर्थः। मौनव्याख्या मौनेन यतः ब्रह्मणः ब्रह्मतत्त्वं साक्षात् शब्दैः प्रतिपादनं कर्तुम् अशक्यत्वात् मौनेन इत्यर्थः। तापि शब्दैः एव ब्रह्मतत्त्वस्य प्रतिपादनं भवति। अत्र तु शिष्याः तु उत्तमशिष्याः। अतः शब्दैः विना ब्रह्मणः स्वरूपं प्रकाशयति दक्षिणामूर्तिः। मौनव्याख्या इति अर्थः लक्षणया बोधनम् इति स्वीकृत्य लक्षणया बोधनम्। अतः मौनव्याख्या प्रकटितपरब्रह्मतत्त्वम् इति तत्र उच्यते। परब्रह्मणः स्वरूपं लक्षणावृत्त्या प्रकाशितं वर्तते, न तु साक्षात् शब्दैः इत्यर्थः। मौनव्याख्या तत् परब्रह्मतत्त्वं यत् प्रकाशितं तत् परब्रह्म इति उच्यते। यत् पूर्णं परम् अनन्तं भवति तत् परब्रह्मतत्त्वं। दक्षिणामूर्तिः इति परब्रह्मतत्त्वं दक्षिणामूर्तिः एव परब्रह्मतत्त्वः। दक्षिणामूर्तिः इति पदं बहु प्रियसमासस्य रूपमस्ति। दक्षिणा परब्रह्मतत्त्वप्रकाशिका मूर्तिः इत्युक्ते स्वरूपम् इति अन्यः अर्थः अपि वक्तुं शक्यते। दक्षिणा इति युक्ते ब्रह्मतत्त्वप्रकाशिका दक्षिणा मूर्तिः स्वरूपम्। ब्रह्मतत्त्वप्रकाशिका स्वरूपम् दक्षिणामूर्तिः यस्य सः दक्षिणामूर्तिः। अर्थात् यः ब्रह्मतत्त्वं प्रकटयति सः एव दक्षिणामूर्तिः। सः ईश्वरः परमात्मा। सः दक्षिणामूर्तिः युवा वर्तते इत्युक्ते सदा नूतनः, नित्यनूतनः।
नित्ययुवा नित्यतरुणः इत्युक्ते कालतत्त्वेन कदापि न बाधितः भवति। अतः ईश्वरः आत्मा। छान्दोग्य उपनिषदि ईश्वरः अष्टगुणैः स्तुतः अस्ति। यः आत्मा अपगतपाप्मा विजरः विमृत्युः विशोकः विजिगत्सः अपिपासः सत्यकामः सत्यसङ्कल्पः इति सः अन्वेष्टव्यः स विजिज्ञासितव्यः इति अष्टैः गुणैः ईश्वरः वर्णितः अस्ति। तत्र एकः गुणः वर्तते विजरः। विजरः इत्युक्ते यः कदापि वृद्धत्वं न प्राप्नोति, विजरः। ईश्वरः काल अतीतत्वात् सदा युवा भवति नित्ययुवा विचरः सदैव नूतनः युवा अस्ति। यद्यपि भगवान् दक्षिणामूर्तिः स्वयं युवा अस्ति, तथापि दक्षिणामूर्तिं परितः ये स्थिताः शिष्याः सर्वे ते सर्वे वृद्धाः सन्ति। शिष्याः वृद्धाः, गुरुः युवा। दक्षिणामूर्तिः ऋषिगणैः वसिष्ठान्ते ऋषिगणैः संवृतः अस्ति। वसिष्ठान्ते वसदृशिगणैः इति विशेषणेन दक्षिणामूर्तिः वर्णितः अस्ति। वसिष्ठ इति शब्दः अतिशायने वशीयान् वसिष्ठ इत्युक्ते अतीव वृद्धाः, परमवृद्धाः इत्यर्थः। ते अन्ते वसत्, अन्तेवासिनः। अन्ते वसति इति शब्दस्य अर्थः शिष्यः इति अर्थः। शिष्यः गुरुकुले वसन्ति, गुरुणा सह एव निवसन्ति, अतः अन्ते वासिनः समीपवासिनः, अन्तेवासिनः। एते सर्वे शिष्याः ब्रह्मनिष्ठ ऋषिगणैः इति विशेषणेन अत्र वर्णिताः सन्ति। तेषां परमयोग्यतामपि सूचितम्। ब्रह्मनिष्ठत्वं ब्रह्मनिष्ठैः। यदि ते सर्वे ब्रह्मनिष्ठाः, अत्र अस्माकं मनसि एकः सन्देहः उत्पद्यते। यदि एते सर्वे ब्रह्मनिष्ठाः, ब्रह्मणि निष्ठाः, तर्हि किमर्थं उपदेशं याचन्ते? तेषाम् उपदेशेन किं प्रयोजनं? ते तु ब्रह्मनिष्ठाः एव। अतः अत्र ब्रह्मनिष्ठैः इति अस्य अर्थः सगुणब्रह्मनिष्ठैः इति स्वीकरणीयः। सगुणब्रह्मनिष्ठाः ते सर्वे सगुणब्रह्म उपासनायां निष्ठाः संलग्नाः आसन्। सगुणब्रह्मनिष्ठैः, सगुणब्रह्मनिष्ठावद्भिः इति अर्थः स्वीकरणीयः। यदि निर्गुणब्रह्मनिष्ठैः, तत्र दोषः भवति। ते सर्वे ब्रह्मनिष्ठाः एव, किमर्थं तेषाम् उपदेशः आवश्यकः न। अतः सगुणब्रह्मनिष्ठैः ते सर्वे उपासनायां प्रतिबद्धाः संलग्नाः आसन् इत्यर्थः। आचार्येन्द्रम्, आचार्याणामपि इन्द्रः परमाचार्यः इत्यर्थः। आचार्याणाम् इन्द्रः राजा। आचार्येन्द्रम् करकलितचिन्मुद्रम्
दक्षिणामूर्तिः चिन्मुद्रां धारयति, हस्ते चिन्मुद्रां धारयति, करकलिते चिन्मुद्रम्। मुद्रा इति युक्ते हस्तेन क्रियमाणः सङ्केतः, जस्चर्, तदेव मुद्रा इति। चिन्मुद्रा, चिन्मुद्रा इति, चिन्मुद्रा इति कश्चन सङ्केतः। चिन्मुद्रायां तर्जनी अन्येभ्यः अङ्गुलिभ्यः पृथक् भवति। तर्जनी त्रिभ्यः अङ्गुलिभ्यः पृथक् भवति। सामान्यतः कथं भवति? तर्जनी अन्येभ्यः अङ्गुलिभ्यः समीपे भवति, अङ्गुष्ठात् दूरे तिष्ठति। अत्र तर्जनी भवति जीवात्मनः स्वरूपम्। सा यदा अन्यत्रिभिः अङ्गुलिभ्यः युक्ता भवति तदा सा स्थूलसूक्ष्मकारणशरीरैः तादात्म्यं प्राप्नोति। एतत् तादात्म्यमेव अहङ्कार ममकार रागद्वेषरूपस्य दुष्टचतुष्टस्य कारणं भवति। यदा जीवात्मा एताभिः तिसृभिः त्रिशरीरैः स्थूल सूक्ष्म कारण शरीरैः सह संलग्नः भवति तदा सः अहङ्कार ममकार रूपः भूत्वा संसारात् कदापि मुक्तुं न शक्नोति। अतः गुरु किं करोति? त्वं जीवात्मानं अनात्मानः सकाशात् पृथक् कर्तुं शिक्षेताः इति उपदिशति। जीवात्मानम् अनात्मनः पृथक् कुरु। पृथक्करणं पृथक्करणं तु अङ्गुल्यां विषये कर्तुं शक्नुमः। पृथक्करणं तु अत्र न शारीरकं वर्तते। आत्मनः विषये विवेकद्वारा बुद्धौ ज्ञानेन पृथक्करणं जीवात्मानं पृथक् कर्तुं शक्यते। पृथक् कृत्वा अङ्गुष्ठः परमात्मा, तर्जनी जीवात्मा। अतः पृथक् कृत्वा परमात्मना सह यदा मेलनं कुर्मः तदेव चिन्मुद्रा। तत् जीवात्म परमात्मनोः ऐक्यं। जीवात्मा अनात्मनः पृथक्करणं। कथं पृथक्करणं? बोधरूपेण। पूर्वं मम अभिमानमस्ति, अहं शरीरवान्। ज्ञानादनन्तरम् अहं शरीरम्, अहं न तु शरीरवान्, अहम् आत्मा। अहं शरीरमनसङ्गातः न, यद्यपि मम शरीरमनसङ्गातः अस्ति तथापि अहं तु शरीरवान्। मम इन्द्रियाणि मनः शरीरमस्ति, किन्तु अहं न शरीरमनसङ्गातवान् इति पृथक्करणं बुद्ध्या। तदेव तत्त्वबोधे अपि उच्यते। आत्मनः परिभाषा: आत्मा कः? स्थूलसूक्ष्मकारणशरीरात् व्यतिरिक्तः, पञ्चकोशातीतः, अवस्थात्रयसाक्षी, सच्चिदानन्दरूपः सम्यक् तिष्ठति, स आत्मा। अतः एवम् अनात्मनः पृथक् कृतः जीवात्मा परमात्मना सह मेलनम्। अङ्गुष्ठः परमात्मनः स्वरूपम् अस्ति। जीवात्मा अनात्मनः विमुक्तः भूत्वा परमात्मानम् अङ्गुष्ठं स्पृशति तदा एकं वृत्तं सिद्ध्यति। वृत्तस्य आदिः कः? आदिः अन्तः वा न भवति। अतः एव अनादि अनन्तम्।
जीवात्मा परमात्मना सह एकीभवति इत्युक्ते जीवब्रह्मणोः ऐक्यं जीवस्य स्वरूपं तथा ब्रह्म परमात्मनः स्वरूपं ब्रह्म एव। अतः एव आत्मा न जायते न म्रियते न कदाचित् भूत्वा न भविता न भूयः इति अहं नित्यब्रह्म अस्मि इति तदेव उपनिषदां सारः। तदेव चिन्मुद्रया ज्ञापयति दक्षिणामूर्तिः। एषा मुद्रा परमा मुद्रा, तदेव व्याख्यानं भवति अत्र चिन्मुद्रा। यदा तर्जनी अङ्गुष्ठं प्रशति तत्र तदा तयोः मध्ये कोऽपि भेदः न अवशिष्यते, तदेव तत् त्वम् असि इति महावाक्यतत्त्वस्य प्रदर्शनं भवति। चिन्मुद्रा ज्ञानस्य पराकाष्ठा भवति। जीवब्रह्म ऐक्यं तत् त्वम् असि, तदेव चिन्मुद्रया उपदिष्टं भवति। करकलितचिन्मुद्रमानन्दरूपम् आनन्दरूपम् आनन्दस्य साक्षात् मूर्तिः दक्षिणामूर्तिः। आनन्दस्य मूर्तिः आनन्दः कुतः प्राप्यते इति पृच्छति। आनन्दः तस्य समाधानं चतुर्थ्यौ पङ्क्तौ अस्ति, स्वात्मारामम् इति। अस्य अर्थः यः स्वस्य आत्मनि एव रमते आनन्दं विन्दति सः स्वात्मारामः। सः भाग्येभ्यः विषयेभ्यः सुखं न अपेक्षते, स्वतः एव पूर्णानन्दस्वरूपः अस्ति स्वात्मारामम्। अतः एव आनन्दरूपं सदा आत्मनि स्वस्मिन् आत्मनि रमते। मुदितवदनं मुदितम् इत्युक्ते मन्दहास्य युक्तम् इत्यर्थः। वदनम् इत्युक्ते मुखं, प्रसन्नवदनं हसितमुखम् इत्यर्थः। तं दक्षिणामूर्तिम् अहम् ईडे नमस्करोमि, स्तौमि, पूजयामि। एषः श्लोकः स्वयं प्रकाशयति इति न इति आचार्यः तेन कृतः अस्ति। दक्षिणामूर्ति व्याख्याने द्रष्टुं शक्यते अयं श्लोकः। सः श्लोकः प्रथमश्लोकः वर्तते। मूलश्लोकपठनात् पूर्वम् एते ध्यानश्लोकाः अस्माभिः पठ्यन्ते। एतदेव अस्य श्लोकस्य अर्थः। एतत् दृष्टं गतवर्गे अस्माभिः दृष्टम्। इदानीं द्वितीयध्यानश्लोकः। वटविटपि समीपे भूमिभागे निषण्णम्। अत्र अपि पश्यतु, अन्ते अस्ति अहं नमामि। अहं नमामि, नमामि इति क्रियापदं। नमामि कः? अहं नमामि, अहं नमस्करोमि। अहं कं नमस्करोमि? जन्म मरण दुःखच्छेददक्षं नमामि। सर्वाणि पदानि यानि पदानि वर्तन्ते ते सर्वे विशेषणानि। दक्षिणामूर्तिदेवं नमामि, दक्षिणामूर्तिदेवं पदस्य विशेषणानि। जन्म मरण दुःखच्छेददक्षं नमामि, दक्षिणामूर्तिदेवं नमामि, त्रिभुवनगुरुमीशं नमामि। ततः मुनिजनानां ज्ञानदातारमारात् वटविटपि समीपे भूमिभागे निषण्णं त्रिभुवनगुरुमीशं दक्षिणामूर्तिदेवं जननमरणदुःखच्छेददक्षं तं दक्षिणामूर्तिम् अहं नमामि। यः ज्ञानेन संसारदुःखं विनाशयितुं समर्थः सः दक्षिणामूर्तिः जनन मरण दुःखच्छेददक्षः तं दक्षिणामूर्तिदेवं
नमामि तस्मै नमः। पूर्वोक्तविशेषणैः विशिष्टः अस्ति दक्षिणामूर्तिः। सः कुत्र अस्ति? वटविटपि समीपे वटवृक्षः अस्ति, विशालवटवृक्षः। वटवृक्षस्य अधः भूमिभागे भूमौ उपविष्टम् अस्ति। तत्र उपविश्य किं करोति दक्षिणामूर्तिः? सकलमुनिजनानां ज्ञानदातारं सः तत्र उपविश्य सर्वेभ्यः मुनिभ्यः ज्ञानप्रदायकः दक्षिणामूर्तिः ज्ञानं ददाति। सर्वेभ्यः मुनिभ्यः ज्ञानप्रदायकः दक्षिणामूर्तिः। मुनिः इति अस्य अर्थः, पदस्य अर्थः मननशीलः। मननात् मुनिः अथवा मौनात् मुनिः अपि वक्तुं शक्यते। मननात् मुनिः अथवा मौनात् मुनिः इति व्युत्पत्त्या अपि ज्ञायते। मौनम् इत्युक्ते अति भाषणं न करणीयं। मौनं ते अधिकं न वदन्ति, मौनेन तिष्ठन्ति शिष्याः। तत्र मननात् च मुनिः इति इत्युक्ते ते सर्वे अधिकारिणः, प्रौढ अधिकारिणः। ते मौनेन चित्त एकाग्रतया दक्षिणामूर्तिनः उपदेशं प्राप्तवन्तः। अतः एव मुनिः ते अन्यपदमपि अस्ति, सकलमुनिजनानां ज्ञानदातारं। ज्ञानं ददाति इति ज्ञानदाता। आरात् इति पदमस्ति। आरात् इति पदस्य अर्थः साक्षात् अपरोक्षतया स्पष्टं प्रत्यक्षं च इति अर्थः। आरात् अपरोक्षतया सकलमुनिजनानां ज्ञानदाता दक्षिणामूर्तिः। अपरोक्षतया सकलमुनिजनानां ज्ञानदाता दक्षिणामूर्तिः। आरात् इति पदस्य अर्थः साक्षात्, अपरोक्षतया इत्यर्थः। अपरोक्षतया ज्ञानं ददाति। सः त्रिभुवनगुरुः दक्षिणामूर्तिः, अर्थात् त्रयाणां लोकानां स्वामी, जगद्गुरुः। अत्र पदच्छेदः सम्यक् करणीयः। त्रिभुवनगुरुम् ईशम् इति। सः जगत्स्रष्टा, जगतः पाता, जगतः हर्ता च अस्ति। सः दक्षिणामूर्ति देवः त्रिभुवनगुरुम् ईशं। त्रयाणां भुवनानां गुरुः सः ईशः। त्रिभुवनानां गुरुः ईशः च। ईशः इति ईशितकर्ता। सः एव सृजति, सः एव भाति, सः एव संहारमपि करोति। सः दक्षिणामूर्तिदेवः जननमरणदुःखच्छेददक्षः। दक्षः इत्युक्ते समर्थः, चतुरः, परमचतुरः इति अर्थः। छेदः विनाशः। सः जन्म मरण
जनन जन्म मरण दुःखस्य दुःख दुःखस्य विनाशं कर्तुं समर्थः जनन मरण दुःख छेददक्षम् जन्मना दुःखं मरणादपि दुःखमेव अतः दुःखस्य संसार दुःखमेव दुःखस्य दुःखरूपसंसारस्य विनाशं कर्तुं समर्थः तं नमामि अस्मिन् संसारे जरा मरणभयम् अतीव प्रबलम् अस्ति मरणं तु निमिषमात्रेण भवति किन्तु जरा तु दीर्घकालं व्याप्य अस्माकं कष्टं ददाति अतः एव सर्वे जनाः वृद्धत्वात् अधिकं बिभ्यति किमर्थं वृद्धावस्थायाम् अधिक दुःखानि सम्भवन्ति ते सर्वान् सोढुम् अस्माभिः भयम् अस्ति अतः मरणोत्तरं मरणविषये अपि भयम् अस्ति मरणोत्तरं पुनर्जन्म भयमपि अस्ति मरणात् पूर्वं जीवन एव भयम् अस्ति जीवनसमये भयम् अस्ति मरणकाले अपि भयम् अस्ति मरणोत्तरमपि पुनर्जन्म भयम् अस्ति अतः एव उच्यते पुनरपि मरणं पुनरपि जननम् इति अतः तस्य पुनर्जन्म जन्म भयकारणं भवति दुःखकारणं भवति अतः एव सर्वैः विशिष्टशिष्यैः विशिष्टविद्यार्थिभिः मोक्षः इष्यते किमर्थं मोक्षं प्राप्य दुःखात् विमुक्तः भवति इति पुनर्जन्म राहित्यं मोक्षः तदेव श्रेष्ठं वरम् इति कृत्वा एतादृशं संसारभयात् विमुक्तः भवितुम् इच्छामि इति तत्तु ज्ञानेन एव भवति संसारस्य कारणम् अविद्या नाशः तु विद्यया एव भवति तदर्थमेव विशिष्टैः विद्यार्थिभिः गुरुसमीपं गत्वा तैः गुरुणा उपदिष्टं ब्रह्मतत्त्वं प्राप्य मुक्ताः भवन्ति अतः कः समर्थः जन्म मरण छेदे भगवान् एव दक्षिणामूर्तिः एव गुरुः एव सः संसारभय छेदतक्षम् संसार भयं येन विनश्यते सः दक्षिणामूर्तिः तं संसार जनन मरण इत्युक्ते संसारः एव जनन मरण चक्रं संसारः संसारात् एव संसारः दुःखमयं संसारात् भयं दुःखम् अतः दुःख भयच्छेददक्षं दक्षिणामूर्तिम् अहं नमस्करोमि अतः एव यतः दक्षिणामूर्तिः दुःख जन्म मरण इत्युक्ते संसार भय छेददक्षः अतः तम् अहं याचे अहं नमामि इत्यर्थः द्वितीय श्लोकद्वारा दक्षिणामूर्तेः प्रशंसां तथा
प्रशंसां कृत्वा नमस्कारम् अपि प्रदर्शयति आचार्यः। तृतीयध्यानश्लोकः वर्तते, तदपि तस्य अर्थः दृष्टः पूर्वं, किन्तु श्लोकः न दृष्टः। इदानीं पश्यामः। चित्रम् इति तृतीयध्यानश्लोकः। एतदपि कस्मिन् व्याख्याने अस्ति। चित्रं वटतरो मूले। चिन्तयामि मानसोल्लास इति वार्तिकायां वर्तते इति। चित्रं वटतरो मूले। वृद्धाशिष्य गुरुः युवा। एतत् प्रथमश्लोकद्वारा उक्तं तदेव अत्रापि। गुरोस्तु मौनं व्याख्यानं। मौनव्याख्याने परब्रह्मतत्त्वं विवाहं मौनव्याख्यानं। गुरोस्तु मौनव्याख्यानं शिष्याः चिन्नसंशयाः भवन्ति इति। अत्र चित्रमिति पदस्य अर्थः आश्चर्यम्। चित्रमित्युक्ते न तु पिक्चर्, फोटो। चित्रमिति आश्चर्यवत् पश्यति कश्चिदैनम् आश्चर्यवत् वदति इति अस्ति किल गीतायां श्लोकः। चित्रम् आश्चर्यमिति अर्थः। चित्रं दृष्ट्वा अपि ज्ञातुं शक्यते आश्चर्यमेव, विचित्रमेव। मूर्तेः चित्रं तत्र द्रष्टुं शक्यते। वटतरुमूले शिष्याः सन्ति। ते सर्वे वृद्धाः। किं चित्रं, किं विचित्रं। तत्र वृक्षस्य अधः सर्वे शिष्याः वृद्धाः, अतिवृद्धाः सन्ति, किन्तु गुरुः युवा अस्ति। सामान्यतः लोके किं भवति, गुरुः वृद्धः भवति, शिष्याः युवानः भवन्ति। किन्तु अत्र सर्वं विपरीतम् अस्ति। तदेव विचित्रम् आश्चर्यम् इति उच्यते। वटतरोः मूले वृद्धाः शिष्याः उपविष्टाः, गुरुः युवा अस्ति। एतदेव चित्रम्। एतत् प्रथमं चित्रम्। गुरुः युवा अस्ति, नित्ययुवा अस्ति, सदा तरुणः। कालात् अबाधितः, अतः एव तरुणः। आत्मा कालात् अबाधितः, अतः दक्षिणामूर्तिः नित्ययुवा। नित्ययुवा, नित्यं युवा। अन्यत् आश्चर्यं विचित्रमपि वर्तते अत्र। विचित्रं किं, गुरोस्तु मौनं व्याख्यानं। लोके भाषणं विना ज्ञानसङ्क्रमणं न सम्भवति। किन्तु अत्र आदिगुरुः दक्षिणामूर्तिः मौनेन एव तत्त्वं प्रबोधयति। तां विद्यां बोधयति सः दक्षिणामूर्तिः। या विद्या शब्दातीता अस्ति, यत् वाणी ग्रहीतुं न शक्नोति विद्या, ब्रह्मविद्या, तत् सः मौनेन ज्ञापयति। मौनव्याख्यानं, मौनेन व्याख्यानं। दक्षिणामूर्तिः तां विद्यां या विद्या शब्दैः अध्यापयितुं न शक्यते, तां विद्यां मौनेन अध्यापयति, पाठयति। यत् शब्दैः वक्तुं न शक्यते, तत् सः शब्दैः विना बोधयति। अतः एव व्याख्यानं, तस्य व्याख्यानं केवलं मौनमस्ति। मौनेन व्याख्याने कृते अपि सर्वे शिष्याः अधिकारिणः, उत्तम अधिकारिणः शिष्याः छिन्नसंशयाः अभवन्। तेषां सर्वे संशयाः विनष्टाः, समूलैः विनष्टाः। ते सर्वे निर्मलं ज्ञानं प्राप्तवन्तः। शिष्यास्तु छिन्नसंशयाः। गुरुः उपदिशति। कथम् उपदिशति? मौनेन, मौनव्याख्यानेन उपदिशति। शिष्याः गुरोः उपदेशं
प्राप्य ज्ञात्वा सम्यक् गृहीत्वा तेषां संशयाः अपि छिन्नाः विनष्टाः अभवन्। गुरोः प्रवचनं मौनमेव, तदेव वैशिष्ट्यं विचित्रम्। संशयनिवृत्तिः भवति शिष्याणां, तदपि अन्यत् विचित्रं चित्रं। छिन्नाः संशयाः येषां ते छिन्नसंशयाः। छिन्नमिति पदस्य अर्थः विनाशितं, समूलात् कर्तितम् इत्यर्थः। संशयः इत्युक्ते सन्देहः, छिन्नसंशयाः इति पदेन शिष्याः सूच्यन्ते। तेषां सर्वे संशयाः गुरुमुखात् प्राप्तेन उपदेशेन मौनव्याख्यानेन विनष्टाः इति। तेषां सर्वे संशयाः विगताः, भ्रमाः नष्टाः, तदेव विचित्रम् आश्चर्यम्। यद्यपि गुरुः न भाषते तथापि शिष्याणां संशयाः विनष्टाः अभवन्। एषः एव दक्षिणामूर्तेः महिमा। अतः एव उक्तं चित्रं विचित्रम् इति। पटतरोः मूले अधः गुरुः दक्षिणामूर्तिः आदिगुरुः उपविष्टवान्। तस्य परितः वृद्धाः शिष्याः उपविष्टवन्तः। गुरुः उपदिशति व्याख्यानम् उपदेशं श्रुत्वा शिष्याः छिन्नसंशयाः संशयरहिताः, संशयाः छिन्नाः तेषाम् अभवन् इति तस्य श्लोकस्य अर्थः। चतुर्थध्यानश्लोकः वर्तते। निधये सर्वविद्यानां निधये दक्षिणामूर्तये नमः अहं नमस्करोमि। सर्वविद्या निधिः सर्वविद्यानां, सः सर्वासां विद्यानां कोशः निधिः, सर्वविद्यानां निधिः इत्युक्ते सः समस्तज्ञानानां परविद्यानाम् अपरविद्यानां च आधारः, निधिः, कोशः इत्यर्थः। सर्वविद्यानाम् इति पदेन ज्ञायते यत् सः केवलं परविद्यां न, किन्तु अपरविद्यां च पूर्णतया सः जानाति। अतः एव सर्वज्ञः सर्वविद्यानां निधिः। तस्मै अहं नमस्कारं करोमि। सः भिषक्, भवरोगिणां भिषक् इत्युक्ते वैद्यः। अत्र कीदृशः वैद्यः? विशेषवैद्यः, विशेषचिकित्सकः अस्ति। रोगः कः? भवरोगः, संसाररोगः। संसारात् जनाः दृष्टम् अनुभवन्ति संसाररोगः। दक्षिणामूर्तिः विशेषवैद्यः भिषक् भवति भवरोगस्य। अतः भवरोगं संसाररोगं शमयति। भवरोगभिषक्। एवं संसारः एकः रोगः एव। दक्षिणामूर्तिः तस्य रोगस्य निवारकः, विनाशकः, भिषक् वैद्यः। भव इत्युक्ते यत् भव इत्युक्ते भवनम् इत्यर्थः। भवनं परिवर्तनं, निरन्तरपरिवर्तनं भवति संसारे, जगति। संसारे एतत् परिवर्तनं भवति। कदापि न तिष्ठति, परिवर्तनमेव भवति। परिवर्तनं विना न तिष्ठति, तदेव दुःखस्य कारणं भवति। यत् वस्तु अस्माभिः इष्टं
तद्वस्तु अनन्तरम् अनिष्टं भवति, परिवर्तनं वस्तुनः परिवर्तनमपि भवति, अस्माकं बुद्धौ अपि परिवर्तनं भवति। अतः परिवर्तनं भवः, यत् वस्तु अस्माभिः पूर्वम् इष्यते तद्वस्तु अधुना न इष्यते। अतः परिवर्तनं द्रष्टुं शक्यते वस्तुषु। वस्तुनः सदा परिवर्तनं भवति, वस्तुनः परिवर्तनं भवति। परिवर्तनमेव संसारस्य वास्तविकस्थितिः। अतः एव जनाः सुरक्षाः अनुभवन्ति, असुरक्षत्वम् अनुभवन्ति। असुरक्षत्वम् इत्युक्ते इन्सेक्यूरिटि, संसारभयं, तदेव संसारभयम्। प्रतिदिनं भयेन भीताः सन्ति जनाः। इष्टवस्तुप्राप्तये तृप्तिः अथवा तात्कालिक आनन्दप्राप्तिः, अनिष्टवस्तुप्राप्तये दुःखम् अथवा भीतिः। इष्टवस्तु प्राप्त्यनन्तरमपि भीतिः, भयः अथवा दुःखम् अस्ति। इष्टवस्तु तदा एतावत् न तिष्ठति, तस्य परिवर्तनं भवति। अतः अस्य महारोगस्य, संसारभयस्य, संसारदुःखस्य औषधं केवलं भगवता दक्षिणामूर्तिना एव दातुं शक्यते। अतः भवरोगिणा पिशक् इति। दुःखमेव संसारः इति उच्यते। अत्र संसाररोगस्य निवारणाय सः साक्षात् वैद्यः, वैद्यनाथः। अत्र भिषजे इति चतुर्थी विभक्तिपदं। भिषजे नमः इति अव्ययपदमस्ति, अतः भिषजे भवरोगिणा। तस्मै नमः, सर्वलोकानां गुरवे तस्मै नमः। सर्वलोकानां समस्तजगतां गुरुः आचार्यः दक्षिणामूर्तिः, तस्मै मम नमस्कारः। तम् अहं नमस्करोमि। दक्षिणामूर्तये नमः इति अस्य ध्यानश्लोकस्य अर्थः। चतुर्थध्यानश्लोकः। अनन्तरं पञ्चमश्लोकः वर्तते। ॐ नमः प्रणवार्ताय दक्षिणामूर्तये नमः इति। प्रणवार्ताय नमः, शुद्धज्ञानैकमूर्तये नमः, निर्मलाय शान्ताय दक्षिणामूर्तये नमः। अत्र प्रणवः इति अस्य पदस्य अर्थः कः? प्रकर्षेण नूयते अनेन इति प्रणवः। कुत्रापि अस्माभिः दृष्टं प्रणवः इति पदस्य अर्थः नूयते, स्तूयते इत्यर्थः। प्रकर्षेण स्तूयते, नूयते अनेन इति प्रणवः। अर्थात् ईश्वरस्य श्रेष्ठतमं नाम ओङ्कारः। तदेव श्रेष्ठतमं नाम ईश्वरस्य। यद्यपि ईश्वरस्य बहूनि नामानि सन्ति, तथापि श्रेष्ठतमनामम् ओम् इति पदेन ईश्वरः विहितः भवति। श्रेष्ठतमं नाम प्रणवः। ओम् प्रणवार्ताय। माण्डुक्य उपनिषदि अपि ओङ्कारस्य माध्यमेन ईश्वरः सगुणनिर्गुण ब्रह्मणः स्वरूपं प्रकाशितमस्ति। ओङ्कारशब्दे तत्र अकारः वर्तते। अकारात् विराट् पुरुषं सूचयति विश्वम्। अकारात् हिरण्यगर्भं सूचयति तैजसं। तद्वत् मकारात् अन्तर्यामिनं राज्ञं सूचयति। अतः ओङ्कारः सगुण ब्रह्म अस्ति।
ओङ्कारम् उच्चारयित्वा तदनन्तरं यत् अमात्रं वर्तते मौनं तत् निर्गुणब्रह्म तुरीयं निर्गुणब्रह्म उपनिषत् दर्शयति ओङ्कार ओम् इति उक्त्वा उच्चार्य अनन्तरं यत् मौनं तिष्ठति अमात्रं तिष्ठति तत् तुरीयं चतुर्थ अवस्था चतुर्थ इति कापि अवस्था अस्ति यत् वर्तते सर्वासु अवस्थासु तदेव सदा तिष्ठति तत् अमात्रं मौनम् अकार उकार मकारेण सगुण ब्रह्मणः अभिहितं भवति अमात्रेण निर्गुण ब्रह्म अभिहितं भवति तदेव ओङ्कारस्य अर्थः ओङ्कारः एतावदेव माण्डूक्योपनिषदि ओङ्कारस्य स्वरूपं प्रकाशितमस्ति एतादृश ओङ्कारस्वरूपः एव दक्षिणामूर्तिः प्रणवः सः प्रणवार्थाय शुद्धज्ञानैकमूर्तये शुद्धचैतन्यं ज्ञानम् इति चैतन्यं शुद्धज्ञानैकमूर्तये रूपाणि तु आगन्तुकानि उपादयः आगच्छन्ति निर्गच्छन्ति किन्तु चैतन्यं निजस्वरूपं चैतन्यं तत् न जायते न म्रियते भूत्वा भविता न वा न भूयः अतः शुद्धचैतन्यं केवलं शुद्धचैतन्यं निर्मलरहितं मलरहितः शुद्धज्ञानैकमूर्तये दक्षिणामूर्तये नमः शुद्ध इति युक्ते तत्र मलः नास्ति मलरहितः इत्यर्थः शुद्धः इत्युक्ते शुद्धः इत्युक्ते मलरहितः तत्र उपाधिरूपमलः नास्ति उपाद्या न तु आरोपितं भवति यत् पारमार्थिक दृष्ट्या यत् वर्तते चैतन्यं तस्मिन् या उपाधिः आरोपिता तस्मिन् या उपाधिः आरोपिता अज्ञानेन तेन चैतन्यम् अशुद्धः न भवति किन्तु अस्माभिः एतावत् चिन्त्यते अहं संसारी अहं दुःखी मम सुरक्षा नास्ति इति यत् चिन्तनं वर्तते तदेव मलम् अतः चैतन्यं मलरहितः निर्मलः इति वक्तुम् इच्छया अत्र उच्यते ईश्वरः इत्युक्ते आत्मा शुद्धज्ञानैकमूर्तिः तत् आत्मा तु सदा शिवः सदा शुद्धः सदा निर्मलः ईश्वरः शुद्धज्ञानैकमूर्तिः सः ईश्वरः यः ईश्वरः सः एव आत्मा अन्तर्यामी सः निर्मलरहितः उपाधिना कदापि उपाधिना कदापि न उपाधिना कदापि तस्य मलत्वम् आयाति यद्यपि उपाधिः अस्ति तथापि उपाधिना अस्पृष्टः एव अस्ति इत्यर्थः निर्मलः मलरहितः निर्मलाय अतः एव निर्मलाय इति उक्तम् अस्ति शुद्धज्ञानैकमूर्तिः अतः एव निर्मलः तस्मै निर्मलाय मलरहितः सः सदा प्रशान्तः तस्य चित्तं सदा प्रशान्तम् अस्ति विक्षेपरहितः इत्यर्थः प्रशान्ताय निर्मलाय प्रशान्ताय सदा शान्तिस्वरूपः तथा उपनिषदि उक्तं
शान्तं शिवम् अद्वैतं चतुर्थं मन्यते चतुर्थं तुरीय अवस्था चतुर्थम् अतः प्रशान्तं प्रशान्ताय चतुर्थी नमः इति अव्ययपदेन चतुर्थी विभक्तिः भवति अतः प्रशान्ताय दक्षिणामूर्तिः निर्मलः मलरहितः सदा प्रशान्तः शुद्धज्ञानैकमूर्तिः प्रणवस्वरूपः ओमिति पदेन सह कथ्यते तस्मै दक्षिणामूर्तये अहं तस्मै दक्षिणामूर्तये नमः तं दक्षिणामूर्तिम् अहं नमस्करोमि इति तस्य ध्यानश्लोकस्य अर्थः केचित् ध्यानश्लोकाः अपि सन्ति अन्यः एकः अपि अस्ति तदपि अस्माभिः पूर्वं दृष्टम् ईश्वरः एव गुरुः सः एव आत्मा अतः ईश्वर गुरु आत्मा इति एतयोः भेदः नास्ति इति अतः एव उक्तं मूर्ति भेद अभेद मूर्तिभेदविभागिने यद्यपि भेदाः दृश्यन्ते वास्तविकतया न तु अत्र भेदः अस्ति मूर्त्या भेदः किन्तु वास्तविकतया अभेदः एव यः गुरुः सः एव ईश्वरः यः ईश्वरः सः एव गुरुः सः एव आत्मा इति यथा व्योमः आकाशः सर्वतः व्याप्तं भवति तद्वत् आत्मा सर्वव्यापी ईश्वरं व्याप्नोति गुरुं व्याप्नोति आत्मानं व्याप्नोति यत् चैतन्यं तत् व्योमवत् भवति अतः व्योमवत् देहः तस्य तं दक्षिणामूर्तिम् अहं नमस्करोमि इत्यर्थः पुनः एतत् एकं ज्ञानश्लोकम् आगामिकक्षायां पश्यामः दृष्ट्वा मूलश्लोकान् प्रवेशनं कुर्मः ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते ॐ शान्तिः हरिः ॐ श्रीगुरुभ्यो नमः हरिः ॐ धन्यवादः धन्यवाद शांति धन्यवादः